ओम नमो भगवते वासुदेवाय। अथ विंशतितमोऽध्यायः। मैत्रेय उवाच भगवानपि वैकुण्ठः साकं अघवता विभुः यज्ञैर्यज्ञपतिस्तुष्टो यज्ञभुक्तमभाषत। श्रीभगवानुवाच एष ते कारशीद्भङ्गं हयमेधशतस्यः क्षमापयत आत्मानममुष्य क्षन्तुमर्हसि। सुधियः साधवो लोके नरदेवनरोत्तमाः नाभिद्रुह्यन्ति भूतेभ्यो यर्हि नात्मा कलेबरम्। पुरुषा यदि मुह्यन्ति त्वादृशा देवमायया श्रम एव परं जातो दीर्घया वृद्धसेवया। अतः कायमिमं विद्वान् अविद्या कामकर्मभिः आरब्ध इति नैवास्मिन् प्रतिबुद्धोऽनुषज्यते। असंसक्तः शरीरेऽस्मिन् अमुनोत्पादिते गृहे अपत्ये द्रविणे वापि कः कुर्यान् ममतां बुधः। एकः शुद्धः स्वयं ज्योतिः निर्गुणोऽसौ गुणाश्रयः सर्वगुणावृतः साक्षी निरात्मात्मात्मनः परः। य एवं सन्तमात्मानमात्मस्थं वेदपुरुषः नाज्यते प्रकृतिस्थोऽपि तद्गुणैः समयस्थितः। यः स्वधर्मेण मां नित्यं निराशीः श्रद्धयान्वितः भजते शनकैस्तस्य मनोराजन् प्रसीदति। परित्यक्तगुणः सम्यग्दर्शनो विशदाशयः शान्तिं मे समवस्थानं ब्रह्मकैवल्यमश्नुते। उदासीनमिवाध्यक्षं द्रव्यज्ञानक्रियात्मनां कूडस्थमिममात्मानं यो वेदाप्नोति शोभनम्। भिन्नस्य लिङ्गस्य गुणप्रवाहो द्रव्यक्रियाकारकचेतनात्मनः दृष्टासु सम्पत्सु विपत्सु सूरयो न विक्रियन्ते मयि बद्धसौहृदाः। समः समानोत्तममध्यमाधमः सुखे च दुःखे च जितेन्द्रियाशयः। मयोपक्लप्ताखिललोकसंयुतो विधत्स्व वीराखिललोकरक्षणं। श्रेयः प्रजापालनमेव राज्ञो यत्साम्पराये सुकृतात् षष्ठमंशं। हर्तान्यथा हृतपुण्यः प्रजानामरक्षिता करहारोघमत्ति। एवं द्विजाग्र्यानुमतानुवृत्तधर्मप्रधानोऽन्यतमो वितास्याः। ह्रस्वेन कालेन गृहोपयातान् द्रष्टासि सिद्धान् अनुरक्तलोकः। वरं च मत्कञ्चनमानवेन्द्र वृणीष्वतेऽहं गुणशीलयन्त्रितः। नाहम् अखैर्वै सुलभस्तपोभिः योगेन वा यत्समचित्तवर्ती। मैत्रेय उवाच स इत्थं लोकगुरुणा विश्वक्सेनेन विश्वजित् अनुशासित आदेशं शिरसा जगृहे हरेः। स्पृशन्तं पादयोः प्रेम्णा व्रीडितं स्वेन कर्मणा शतक्रतुं परिष्वज्य विद्वेषं विससर्जः। भगवानथ विश्वात्मा प्रथुनोपहृतार्हणः समुज्जिहानया भक्त्या गृहीतचरणाम्बुजः। प्रस्थानाभिमुखोऽप्येनमनुग्रह विलम्बितः पश्यन् पद्मपलाशाक्षो न प्रतस्थे सुहृत्सताम्। स आदिराजो रचिताञ्जलिर्हरिं विलोकितुं नाशगदश्रुलोचनः। न किञ्चनोवाच स बाष्पविक्लवो हृतो बगुह्यामुमधादवस्थितः। अथावमृज्याश्रुकला विलोकयन्नतृप्तदृग्गोचरमाः पुरुषं पदा स्पृशन्तं क्षितिमंस उन्नते विन्यस्तहस्ताग्रमुरङ्गविद्युषः। पृथुरुवाच वरान् विभो त्वद्वरदेश्वराद्बुधः कथं वृणीते गुणविक्रियात्मनां। ये नारकाणामपि सन्ति देहिनां तानीश कैवल्यपते वृणेन च। न कामयेनाथ तदप्यहं क्वचिन्न यत्र युष्मच्चरणाम्बुजासवः। महत्तमान्तर्हृदयान्मुखच्युतो विधत्स्व कर्णायुतमेष मे वर। स उत्तमश्लोकमहन्मुखच्युतो भवत्पदाम्भोजसुधागणानिल। स्मृतिं पुनः विस्मृततत्त्ववर्त्मनां कुयोगिनां नो वितरत्यलं वरैः। यशः शिवं सुश्रव आद्यसङ्गमे यदृच्छया चोपशृणोति ते सकृत्। कथं गुणज्ञो विरमेद्विना पशुं श्रीर्यत्प्रवव्रे गुणसङ्ग्रहेच्छया। अथा भजे त्वाखिल पुरुषोत्तमं गुणालयं पद्मकरे वलालसः। अप्यावयोः एकपतिस्पृधोः कलिः न स्यात् कृतत्वच्चरणैकतानयोः।
जगज्जनन्यां जगदीश वैशसं स्यादेव यत्कर्मणि नः समीहितं करोषि भल्गु अप्युरुदीन वत्सलः स्वएव धिष्णि अभिरतस्य किं तया भजन्त्यथत्वामत एव साधवो व्युदस्तमाया गुणविभ्रमोदयम् भवत्पदानुस्मरणादृते सतां निमित्तमन्यद् भगवन्न विद्महे मन्ये गिरं ते जगतां विमोहिनीं वरं वृणीष्वेति भजन्तमात्थयत् वाचानुतन्द्या यदि ते जनोऽसितः कथं पुनः कर्म करोति मोहितः तुन्माययाद्धा जन ईश खण्डितो यदन्यदाशास्तर्तात्मनोबुधः यथाचरेद् बालहितं पिता स्वयं तथा त्वमेवार्हसि नः समीहितुं मैत्रेय उवाच इत्यादिराजेन नुतः सविश्वदृक् तमाह राजन्मयि भक्तिरस्तुते दिष्ट्येदृशी धीर्मयि ते कृतायया मायां मदीयां तरति स्म दुस्त्यजां तत्त्वं कुरु मयादिष्टमप्रमत्तः प्रजापते मदादेशकरो लोकः सर्वत्राप्नोति शोभनं मैत्रेय उवाच इति वैन्यस्य राजर्षेः प्रतिनन्द्यार्थवद्वचः पूजितो अनुगृहीत्वैनं गन्तुं चक्रयच्युतो मतिं देवर्षिपितृगन्धर्वसिद्धचारणपन्नगाः किन्नराप्सरसोमर्त्याः खगाभूतान्यनेकशः यज्ञेश्वरधिया राज्ञा वाग्वित्ताञ्जलिभक्तिदः सभाजिता ययुः सर्वे वैकुण्ठानुगतास्ततः भगवानपि राजर्षेः सोपाध्यायस्य चाच्युतः हरन्निव मनोमुष्य स्वधाम प्रत्यपद्यत अदृष्टाय नमस्कृत्य नृपः सन्दर्शितात्मने अव्यक्ताय च देवानां देवाय स्वपुरं ययौ श्रीहरये नमः इति श्रीमद्भागवते महापुराणे चतुर्थस्कन्धे विंशतितमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।